ॐ श्रीकृष्णपरब्रह्मणे नमः श्रीमद्भगवद्गीता अध अष्टमोऽध्यायः अक्षरपरब्रह्मयोगः अर्जुन उवाच ॐ किं तद्ब्रह्म किमध्यात्मं किं कर्मपुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अधियज्ञः कथं कोत्र देहेस्मिन्मधुसूदन प्रयाणकाले च कथं ज्ञेयोऽसि नियतात्मभिः श्रीभगवान् उवाच अक्षरं ब्रह्मपरमं स्वभावोऽध्यात्ममुच्यते भवकरो भाव सर्गः कर्मसञ्ज्ञितः अधिभूतं क्षरो भावः पुरुषश्चाधिदैवतम् अधियज्ञोऽहमेवात्र देहे देहभृतां वर अन्तकाले च मामेव स्मरन् मुक्त्वा यः प्रयाति याति नास्त्यत्र संशयः यं यं वापि स्मर ं त्यजत्यन्ते कलेवरं तं तम तमेवैति कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च मय्यर्पितमनोबुद्धिः मा वैश्यस्य संशयम् अभ्यासयोगयुक्तेन चेतसानान्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् ॐ कविं पुराणमनुशासितारम् अणोरणीयां समनुस्मरेद्यः सर्वस्य धातारमचिन्त्यरूपम् आदित्यवर्णं तमसः परस्तात् प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमावेय सम्यक् सतं परं दिव्यं यदक्षरं वेदविदो वदन्ति विदन्ति यद्यतयो वीतरागाः यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं सङ्ग्रहेण प्रवक्ष्ये ॐ सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च मूर्ध्नाधायात्मनः प्राणम् आस्थितो योगधारणाम् कूमित्येकाक्षरं ब्रह्मा व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देऽहं स याति परमां गतिम् अनन्यचेताः सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्धा नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्मा दुःखालयमशाश्वतं नाप्नुवन्ति महात्मानः सिद्धि परमा गताः आब्रह्मभूल्लोकाः पुनरार्तिनोऽर्जुन मामुपेत्य तु कौन्तेया पुनर्जन्म विद्ये सहस्रयुपरे हर्यद्ब्रह्मणो विदुः रात्रिं युगसहस्रान्तां तेहो रात्रविदो जनाः अव्यक्ताद्व्यक्तयः सर्वाः रागमे रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्तसंज्ञके भूतग्रामस्य एवायम् भूत्वा भूत्वा प्रलीयते रात्र्यागमे वशः पार्धा प्रभवत्य हरागमे परस्तस्मात्तु भावो व्यक्तो व्यक्तात् सनातनः यस्य सर्वेषु भूतेषु नश्यत्सु न विनश्यति अव्यक्तोऽक्षर इत्युक्तः माहुः परमां गतिं यं प्राप्य न निवर्तन्ते तद्दाम परमं मम परः पार्धा भक्त्या लभ्यस्त्वनन्यया यस्यान्तस्तानि भूतानि येन सर्वमिदं ततं यत्र काले त्वनावृत्तिम् आवृत्तिं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभा अग्निर्ज्योतिरहशुक्लः षण्मासा उत्तरायणं तत्र प्रयाता गच्छन्ति ब्रह्मब्रह्मविदो जनाः धूमो रात्रिस्तधा कृष्णः षण्मासा दक्षिणायणम् तत्र चान्द्रमसं ज्योतिः योगी प्राप्य निवर्तते शुक्लकृष्णे गतीहेते जगतः शाश्वते मते एकया यात्यनावृत्तिम् अन्यया वर्तते पुनः नैते श्रुती योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन ॐ वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत् पुण्यफलं प्रदिष्टम् अत्येति सत् अत्येति तत् सर्वमिदं विदित्वा योगी परं स्थानमुपैति चाद्यम् ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अक्षरपरब्रह्मयोगो नाम अष्टमोऽध्यायः सर्वं श्रीकृष्णपरब्रह्मपादार्पणमस्तु जय श्रीकृष्णपरमात्मकी जय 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 श्री भगवद्गीताय जय जय ओम